वन्दी वन्दारुमन्दारमिन्दिरानन्दकन्दनम् अमन्दानन्दसन्दोहबन्धुरं सिन्धुराननम् अङ्गं हरेः पुलकभूषणमाश्रयन्ती मृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गली स्तु मम मङ्गलदेवतायाः मुग्धा मुहिर्विदधति वदने मुरारे प्रेमत्रपाप्रणहितानि गता मालादृसोर्मधुकरीव महोत्पले या सा मे श्रियं दिशतु सागरसन्भवाया विश्वामरेन्द्रपदविभ्रमदानदक्षा मानं दहेतुरधिकं मुरविद्विषोऽपि ईर्षन्निषीदतु मयि क्षणमीक्षणाधम् इन्दीवरोदर सहोदरमिन्दिरायाः अमीनिताक्षमधिगम्य मुदा मुकुन्दा मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनिकपद्मनेत्रं भूत्यै भवेन्मम भुजङ्गसेयाङ्गनायाः कालान्भुतालि ललितोरसि कैटभारे धाराधरे स्फुरति या मातः समस्तजगतां महनीयमूर्तिर्भद्राणि दिशतु भार्गवनन्दनायाः बावन्तरे मुरजितः श्रितकौस्तुभेया हारावळीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि पटाक्षमाला कल्याणमावहतु मे कमलालयायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् मधुमाधिनि मन्मथेन मय्या पतेत्तदिह मन्थरमेक्षणार्थं मन्दालसञ्च मकरालयकन्यकायाः दद्यादयानुपवनो द्रविणाम्बुधारा मस्मिन्न किञ्चन विहङ्गसिसौ विषण्णे दुष्कर्मघर्ममपनीय चिराय दूरं नारायणप्रणयिनी ना नयनान्भुवाः इष्टाविशिष्टमतयोऽपि नरा यया दयार्था दृष्टास्ति विष्टपपदं सुलभं भजन्ते दृष्टिः प्रहृष्ट कमलोदरदीप्तिरिष्टां पुष्टिं प्रशीष्ट मम पुष्करविष्टरायाः गीदेवतेति गरुड्वज सुन्दरीति शेकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताय त्यै नमस्त्रिभुवनैकगुरोस्तरुण्ये श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीय गुणार्नवायै शिक्ते नमोस्तु शतपत्रनिकेतनाय पुष्टे नमोस्तु पुरुषोत्तमवल्लभायै नमोस्तु नालीकनिभाननाय नमोस्तु दुग्धो दधिजन्मभूमि नमोस्तु सो सो नमोस्तु नारायन नारायणवल्लभाय नमोस्तु हेमाम्बुजपीठिकायै नमोस्तु भूः ल्लभायै नमोस्तु देव्यै भृगुनन्दनायै नमोस्तु विष्णोरुरसिस्थितायै नमोस्तु लक्ष्मी कमलालयायै नमोऽस्तु दामो न प्रसूत्ये नमोस्तु देवाधिभिरर्चिताय नमोस्तु नन्दात्मजवल्लभाय सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षी द्वन्दनानि दुरिता हरणोद्यतानि मामेव मातरनिसं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोतिवचनाङ्गमानसे स्त्वाम् मुरारी हृदयेश्वरीं भजे सरसि जनयनी सरोजहस्ते धवलतरासुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् दिग्धस्थितिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुजलप्लुताङ्गी प्रातर्नमामि जगतां जननी मशेषा लोकाधिनाथगृहिणी ममृताब्धिपुत्री कमले कमलाक्षवल्लभे त्वम् करुणापुरतरङ्गितैरपाङ्गेः अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः बिल्वाटवी सहस्रपत्रे सुखसन्निविष्टा अष्टां पदाम् प्रणमामि लक्ष्मी कमलासनपाणिना ललाटे लिखिता अक्षरपङ्क्तिमस्य जन्तोः परिमार्जय मातरङ्गिणा ते धनिकद्वारनिवास दुःखदुद्री म्भो जन्मगृहं भवत्या वक्षस्थलं भद्रगृहं मुरारेः कारुण्यतः कल्पय पद्मवासे लीलागृहं मे हृदयरविन्दम् स्तुवन्ति ये स्तुतिभिरमाभिरन्वहं त्रयी मयि त्रिभुवनमातरं रमा गुणाधिका गुरुतरभाग्यभाजिनो भवन्ति ते भुविभुदभावितासयाः कनकधारास्तवं यश्चकराचार्यनिर्मितम् त्रिसञ्चं ह्यः पठे नित्यं सकुबेर समो भवेत्